श्रीमद् वाल्मीकि रामायणं युद्धकाण्डं चतुस्त्रिंशः सर्गः सरमा सीता संवादः अत तां जात संतापां तेन वाक्येन मोदितां सरमाह्लादयामास महीं दग्धामिवाम्बसा ततस्तस्या हितं सख्याश् चिकीर्षन्ति सखी वचः उवाच काले कालज्ञा स्मितपूर्वाभिभाषिणी उत्सहेयमहं गत्वा त्वद्वाक्यम् असिते क्षणे निवेद्य कुशलं रामे प्रतिच्छन्न निवर्तितुं न हि मे क्रममानाय निरालम्बे विहायसि समर्थो गतिमन्वेतुं पवनो गरुडोऽपि वा एवं ब्रुवाणां तां सीतां सरमाभि इदमब्रवीत् मधुरं श्लक्ष्णया वाचा पूर्वशोकाभिपन्नया समर्था गगनं गन्तुमपि च त्वं रसातलम् अवगच्छाद्य कर्तव्यं कर्तव्यं ते मदन्तरे मत्प्रियं यदि कर्तव्यं यदि बुद्धिस्थिता स्थिरा तव ज्ञातुमिच्छामि तं गत्वा किं करोतीति रावणः स हि मायाबलः क्रूरो रावणशत्रुरावणः मां मोहयति दृष्टात्मा पीतमात्रेव वारुणी तर्जापयति मां नित्यं भत्स्यापयति चासकृत् राक्षसीभिः सुघोराभिर्यो मां रक्षति नित्यशः उद्विग्ना शङ्किता चास्मि न त्वस्तं न मनो मम उद्विग्ना शङ्किता चास्मि न स्वस्थं च मनो मम तद्भयाच्छाहमु मुद्विग्ना अशोकवनिकां गता यदि नाम कथा तस्य निश्चितं वापि यद्भवेत् निवेदयेत सर्वं तद्वरो मे स्याद् अनुग्रहः साप्येवं ब्रुवतीं सीतां सरमा मृदुभाषिणी उवाच वचनं तस्या स्पृशन्ति बाष्प विक्लवं येष ते यद्यभिप्रायस्तस्मात् गच्छामि जानकी गृह्य शत्रोरभिप्रायम् उवाचर्पावर्तामि मैथिली गृह्यशत्रोरभिप्रायर्मुवा उपावर्तामि मैथिली एवमुक्त्वा ततो गत्वा समीपं तस्य रक्षसः शुश्राव कथितं तस्य रावणस्य समन्त्रिणः सा श्रुत्वा निश्चयं तस्य निश्चयज्ञा दुरात्मनः पुनरेवागमत् क्षिप्रम् अशोकवनिकां शुभां सा प्रविष्टा ततस्तत्र ददर्श जनकात्मजां प्रतीक्षमानां स्वामेव भ्रष्टपद्मामिव श्रियं तां तु साती पुनः प्राप्तां सरमां प्रियभाषिणीं परिष्वज्य च सुस्निग्धं ददौ च स्वयमासनम् इहासीना सुखं सर्वम् आख्याहि मम तत्त्वतः क्रूरस्य निश्चयं तस्य रावणस्य दुरात्मनः एवमुक्ता तु सरमा सीतया वेपमानया कथितं सर्वमाचष्ट रावणस्य समन्त्रिणः जनन्या राक्षसेन्द्रो वै त्वन्मोक्षार्थं बृहद्वचः अतिस्निग्धेन वैदेहि मन्त्रिवृद्धेन चोदितः दीयतामपि सत्कृत्य मनुजेन्द्राय मैथिली निदर्शनं ते पर्याप्तं जनस्थाने यदद्भुतं लङ्घनं च समुद्रस्य दर्शनं च हनुमतः पदं स रक्षसां युद्धे कः कुर्यान्मानुषो युधि एवं समन्त्रिवृद्धैश मात्रा च बहु बोधितः नत्वा उत्सहते मोक्तुम् अर्थमर्थपरो यथा नोत्सह
मृतो मोक्तुम युद्धे त्वामिति मैथिली सामात्यस्य नृशंसस्य निश्चयो ह्येष वर्तते तदेषां सुस्थिरा बुद्धिर् मृत्युलोभादुपस्थिता भयान् शक्तस्त्वां मोक्तुम् अनिरस्त संयुगे राक्षसानां च सर्वेषामात्मनश्च वधेन हि निहत्य रावणं सङ्ख्ये सर्वतः निशितैः शरैः प्रतिनेष्यति रामस्त्वाम् अयोध्यामसि ते क्षणे एतस्मिन्नन्तरे शब्दो भेरीशङ्खसमाकुलः श्रुतो वै सर्वसैन्यानां कम्पयन् धरणीतलं श्रुत्वा तु तं वानरसैन्यनादम् लङ्कागता राक्षसराजभृत्याः हतौ जसौ दैन्यपरीतचेष्टा श्रेयो न पश्यन्ति नृपस्य दोषात् दोपात् इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे चतुस्त्रिंशः सर्गः।